श्री परमात्मने नमः। यथार्थ गीता श्रीमद्भगवद्गीता अथ सप्तदशोऽध्यायः। षोडशाध्यायस्य अवसाने योगेश्वरेण श्रीकृष्णेन सुस्पष्टम् उदीरितं यत् कामक्रोधलोभानां त्यागोत्तरं भवति कर्मारम्भः यन्मया भूयो भूयः प्रतिपादितम्। यस्य नियतकर्मणः विधानं विना न सुखं न सिद्धिः न च परमगतिर्लभ्यते। अतएव साम्प्रतं त्वदर्थं कर्तव्याकर्तव्ययोः व्यवस्थायां किं कार्यं किञ्च न कार्यम् अस्मिन् सम्बन्धे शास्त्रमेव प्रमाणमस्ति। नान्यत् शास्त्रमपि प्रमाणं, किन्तु अस्मिन् गीताशास्त्रोपरि दृष्टिं देहि। नापरं शास्त्रम् अन्वेष्टव्यम्। अन्यत्रान्वेषणे कृते सति इयं क्रमबद्धता न मेलिष्यति। अतः भ्रान्तिरेव भविष्यति। अत उपरि अर्जुनः प्रश्नं कृतवान् यत् भगवन्, ये जनाः शास्त्रविधिम् उत्सृज्य पूर्णश्रद्धायुक्ताः सन्तः यजन्ते, अर्थात् यजनं कुर्वन्ति, तेषां का गतिः? सात्विकी, राजसी, तामसी वा? कुतो हि पूर्वम् अर्जुनेन श्रुतमासीत् यत् सात्विकराजसतामसगुणाः यावद् विद्यन्ते तावत् यस्याः कस्याः योनेः कारणानि भवन्ति। अतएव प्रस्तुताध्याये आरभतः एव अर्जुनः प्रश्नं कृतवान्। अर्जुन उवाच, ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः, तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। कृष्ण, यो मनुष्यः शास्त्रविधिं परित्यज्य सश्रद्धः यजते तस्य का गतिः भवति? सात्विकी गतिः, राजसी गतिः, तामसी गतिर्वा? यजने देवता यक्ष भूतादयः सर्वे समायान्ति। श्री भगवान् उवाच, त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा, सात्विकी राजसी चैव तामसी चेति तां शृणु। द्वितीयाध्याये योगेश्वरेणोपदिष्टमासीत् यत् अर्जुन, अस्मिन् योगे निर्धारिता क्रिया एका एव अस्ति। अविवेकिनां बुद्धिः अनन्तशाखायुता भवति। अतएव ते अनन्तक्रियाणां विस्तारं कुर्वन्ति। प्रदर्शनार्थं शोभायुक्तायां वाण्यां तां व्यक्तमपि कुर्वन्ति। तेषां वचसां प्रभावो येषां चित्ते प्रभवति, अर्जुन, तेषामपि बुद्धिः विनष्टा भवति, न तु किमपि लभन्ते ते। विधिवत् अस्य भावस्य अत्रापि पुनरावृत्तिः वर्तते यत् ये शास्त्रविधिमुत्सृज्य, अर्थात् शास्त्रविधिं त्यक्त्वा भजन्ते, तेषां श्रद्धापि त्रिधा भवति। अत उपरि श्रीकृष्णेनोक्तम्, मनुष्यस्वभावतः समुत्पन्ना
या श्रद्धा सा सात्विकी राजसी तामसी एवं त्रिधा भवति तां त्वं मत्तः शृणु। मनुष्यस्य हृदये श्रद्धा इयम् अविरलास्ति। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो यो यच्छ्रद्धः स एव सः। भारत, सर्वेषां मनुष्याणां श्रद्धा तेषां चित्तवृत्त्यनुरूपा भवति। पुरुषोऽयं श्रद्धामयः। अतएव यः पुरुषः यथा श्रद्धावान् अस्ति स स्वयमपि तदेवास्ति। प्रायः जनाः पृच्छन्ति अहं कोऽस्मि, कश्चित् कथयति अहम् आत्मास्मि, किन्तु नहि। अत्र योगेश्वरः कृष्णः भणति यत् यादृशी श्रद्धा यथा वृत्तिः तथैव पुरुषो भवति। गीता योगदर्शनमस्ति। महर्षि पातञ्जलिः अपि योगी आसीत्, तस्य योगदर्शनमस्ति। योगः किमस्ति? तेनोक्तं योगश्चित्तवृत्तिनिरोधः, अर्थात् चित्तवृत्तीनां सर्वथा विरामः योगः कथ्यते। केनचित् पुरुषेण परिश्रमं कृत्वा चित्तावरोधः कृतः तर्हि को लाभः? तदा द्रष्टुस्वरूपेव स्थानम्, अर्थात् तस्मिन् समये द्रष्टायं जीवात्मा स्वशाश्वतस्वरूपे स्थितः भवति। किं स्वरूपस्थितेः पूर्वं स मलिन आसीत्? अत्र कथयति पतञ्जलिः वृत्तिसारूप्यमितरत्र, अर्थात् अपरस्मिन् समये यथा वृत्तेः रूपं भवति तथैव स जीवात्मा द्रष्टा वा। अत्र योगेश्वरः श्रीकृष्णः कथयति अयं पुरुषः श्रद्धामयोऽस्ति, श्रद्धया परिव्याप्तः, क्वचिन्न क्वचित् श्रद्धावश्यं भवति। यादृशश्रद्धावान् अस्ति सोऽपि तथैव। यथा वृत्तिः तथा पुरुषः। तं प्रति तिसॄणां श्रद्धानां विभाजनं करोति कृष्णः। यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः। तेषु सात्विकपुरुषाः देवान् पूजयन्ति, राजसपुरुषाः यक्षराक्षसाञ्च पूजयन्ति, तथा अन्ये तामसपुरुषाः प्रेतभूतान् पूजयन्ति। ते पूजने अविरामपरिश्रममपि कुर्वन्ति। अशास्त्रविहितं घोरं तप्यन्ते ये तपोजनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः। ते मनुष्याः शास्त्रविधिरहितं घोरं कल्पितम्, अर्थात् कल्पितक्रियां विरच्य तपः कुर्वन्ति। दम्भाहङ्काराभ्यां युक्ताः कामनासक्त्योश्च बलेन च निबद्धाः। कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं
तान् विद्यासुरनिश्चयान्। ते शरीररूपे भूतसमुदायम् अन्तःकरणे च स्थितं माम् अन्तर्यामिनमपि कृशं कुर्वन्ति, अर्थात् निर्बलं कुर्वन्ति। आत्मा प्रकृतेः विवरेषु सम्प्राप्य विकारैः दुर्बलायते, यज्ञसाधनैश्च सबलायते। तान् अज्ञानी जनान् अर्थात् अचेतान् त्वं निश्चयरूपेण असुरं जानीहि, अर्थात् ते सर्वे असुराः सन्ति। प्रश्नः पूर्णतामगात्। शास्त्रविधिं विहाय भजनकर्तारः सात्विकपुरुषाः देवान्, राजसपुरुषाः यक्षान्, तामसपुरुषाश्च भूतप्रेतान् अर्चन्ति। केवलं पूजयन्ति एव नहि घोरं तपस्तपन्ति, किन्तु अर्जुन शरीरधारी भूतेषु अंतर्यामी रूपेण स्थितं मां परमात्मानं कृशयन्ति, मत्तः व्यवधानं जनयन्ति, न तु भजन्ते। तान् त्वम् असुरं जानीहि, अर्थात् देवानां पूजकाः अपि सन्ति असुराः। इत अधिकं कश्चित् किं वक्ष्यति? अत इमे यस्य सर्वे अंशमात्रं सन्ति तस्य मूलभूतस्यैकस्य परमात्मनः भजनं कर्तव्यम्। अस्योपरि परमयोगेश्वरः श्रीकृष्णः भूयो भूयो बलं दत्तवान्। आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः, यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु। अर्जुन, यथा श्रद्धा त्रिधा भवति तथा सर्वेभ्यः स्वस्वप्रकृत्यनुसारेण भोजनमपि त्रिधा रोचते। तथैव यज्ञः तपः दानञ्च अपि त्रिप्रकारकाः भवन्ति। तेषां भेदान् त्वं मत्तः शृणु। पूर्वं प्रस्तुतः अस्ति आहारः। आयुः सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः, रस्याः स्निग्धा स्थिरा हृद्या, आहाराः सात्विकप्रियाः। आयुः बुद्धिः बलम् आरोग्यं सुखं प्रीतिश्च संवर्धकाः, रसयुक्ताः पेशलाः स्थिराश्च स्वभावतः हृदयाय प्रियाः भोज्यपदार्थाः सात्विकपुरुषेभ्यः रोचन्ते। योगेश्वर श्रीकृष्णानुसारेण सहजरूपेण हृदयस्य प्रियाः बलारोग्यबुद्धिरायुंषि च परिपोषकाः भोज्यपदार्थाः सात्विकाः सन्ति। ये भोज्यपदार्थाः सात्विकाः सन्ति ते एव सात्विकमनुष्येभ्यः रोचन्ते। तेन स्पष्टं भवति यत् किमपि खाद्यं वस्तु सात्विकं राजसं तामसं च न भवति। तस्य प्रयोगः सात्विकः राजसस्तामसश्च भवति। न दुग्धं सात्विकमस्ति, न पलाण्डुः राजसमस्ति, न च रसो नः तामसमस्ति। यत्र यावत् बलाय बुद्ध्यै आरोग्याय हृदयाय प्रियलग्नस्य प्रश्नोऽस्ति, तर्हि संसारे मनुष्येभ्यः स्वस्वप्रकृतिः वातावरणं परिस्थितेः च अनुकूलतया विभिन्नखाद्यसामग्र्यः प्रियाः भवन्ति। यथा वङ्गीयेभ्यः माद्रेभ्यः
तण्डुलाः प्रियाः भवन्ति। पञ्चनददेशीयेभ्यः करपट्टिकाः प्रियाः भवन्ति। एकतस्तु अरबदेशीयेभ्यः पललाविः नाम ढुम्बाभेडा, चीनदेशीयेभ्यः मण्डुकाः, अपरध्रुवप्रदेशस्य मानवेभ्यः मांसं विना नास्ति निर्वाहः। रूसस्य मंगोलियायाश्च आदिवासिनां खाद्यम् अश्वोऽस्ति। यूरोपवासिनः गां सूकरं चोभयं खादन्ति। पुनरपि विद्यायां बुद्धिविकासे तथा समुन्नतौ अमेरिकिनाः यूरोपवासिनश्च प्रथमश्रेण्यां गण्यन्ते। गीतानुसारेण रसयुक्ताः स्निग्धाः स्थिराः भोज्यपदार्थाः सात्विकाः सन्ति। दीर्घायुष्यकरं स्वास्थ्यानुकूलं बलबुद्धिवर्धकम् आरोग्यकरञ्च पदार्थजातं सात्विकम् अस्ति। स्वभावतः रुचिरः भोज्यपदार्थः हृदयाय सात्विकोऽस्ति। अत्र कुत्रापि कस्यापि खाद्यपदार्थस्य परिवर्तनं न उचितम्। परिस्थितिः परिवेशः देशकालानुसारेण यद् भोज्यं वस्तु सहजभावेन प्रियं लगेत्, जीवनशक्तिं च वितरेत्, तदेव सात्विकः भोज्यपदार्थः। वस्तु सात्विकं राजसं तामसं न भवति। तस्य प्रयोगः सात्विकः राजसः तामसश्च भवति। इत्युक्तसन्तुलनाय यो व्यक्तिः गृहं परिवारं त्यक्त्वा केवलम् ईश्वराराधने लिप्तोऽस्ति, सन्न्यासाश्रमे विद्यते, तेषां कृते मांसमदिरे वर्जमस्ति। कुतो हि अनुभवेन परीक्षितमस्ति यत् ये पदार्थाः आध्यात्मिकमार्गस्य विपरीतं मनोभावं रचयन्ति, अतः एभिः पदार्थैः साधनपथात् पतनस्य अधिका संभावना भवति। ये एकान्तदेशं सेवनकर्तारः सन्ति विरक्ताः, तेषां कृते योगेश्वरः श्रीकृष्णः षष्ठाध्याये आहारस्य कृते एकं नियमं निर्दिष्टवान्, यत् युक्ताहारविहारस्य नाम इमं नियमं ध्याने निधाय आचरणीयम्। यो नियमः भजने सहायकः अस्ति, तावान् एव आहारः ग्रहणीयः। कट्वं ललवणात्युष्ण तीक्ष्णरूक्षविदाहिनः आहारा राजसस्येष्टा दुःखशोकामयप्रदाः। कटुरसान्वितम्, आम्लरसयुतम्, अत्याधिकलवणमिश्रितम्, अत्यन्तोष्णम्, तीक्ष्णम्, शुष्कम्, दाहकारकम्, दुःखचिन्तारोगवर्धकञ्च खाद्यम् राजसपुरुषेभ्यः रोचते। यातयामं गतरसं पूतिपर्युषितं च यत् उच्छिष्टमपि चामेध्यं भोजनं तामसप्रियम्। यद् अशनं प्रहरात् नाम होरात्रयं पूर्वतः एव निर्मितं स्यात्, गतरसं नाम एवं रसरहितं सदुर्गन्धं पर्यूषितम् उच्छिष्टम् अपवित्रम् अपि अस्ति, स आहारः तामसपुरुषेभ्यः रोचते। प्रश्नः पूर्णतां गतः। इदानीं प्रस्तुतः अस्ति यज्ञः।
अफलाकाङ्क्षिभिर्यज्ञो विधिदृष्टो य ईज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः। यो यज्ञः विधिदृष्टः अर्थात् शास्त्रविधिना निर्धारितः कृतः वर्तते, यथा तृतीयाध्याये यज्ञस्य नाम गृहीतम्, चतुर्थाध्याये यज्ञस्य स्वरूपं वर्णितम्, यत् बहवः योगिजनाः प्राणम् अपाने अपानं प्राणे जुह्वति, प्राणापानयोर्गतिं निरुध्य प्राणानां गतिं स्थिरयन्ति, संयमाग्नौ हवनं कुर्वन्ति। अनेन प्रकारेण यज्ञस्य 14 सोपानानि वर्णितानि, यानि सर्वाणि ब्रह्मप्राप्तिं यावत् मार्गस्य दूरीं निवर्तयन्ति, तानि एकस्याः एव क्रियायाः उच्चावचा अवस्थाः सन्ति। संक्षेपतः यज्ञः चिन्तनविशेषस्य प्रक्रियायाः चित्रणमस्ति, यस्य परिणामः सनातनब्रह्मणि प्रवेशो बोध्यः, यस्य विधानम् अस्मिन् शास्त्रे कृतमस्ति। तच्छास्त्रविधानोपरि भूयो भूयो बलं ददाति कृष्णः। अर्जुन, शास्त्रविधिना नियताः कृताः येषां विधानं कर्तव्यमस्ति, तथा यो मनसः निरोधकारकः अस्ति, यः निष्कामेन पुरुषेण विधीयते, सः यज्ञः सात्विकोऽस्ति। अभिसन्धाय तु फलम् दम्भार्थमपि चैव यत् ईज्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजसम्। अर्जुन, यो यज्ञः केवलं दम्भाचरणाय भवेत् उद्वा फलमुद्दिश्य विधीयते, तं यज्ञं राजसं विद्धि। अयं यज्ञकर्ता यज्ञस्य विधिं जानाति, किन्तु दम्भाचरणात् तथा फलं लक्ष्यीकृत्य करोति। यद् अमुकवस्तु प्राप्स्यति, तथा जनाः पश्यन्तु यद् अयं यज्ञं करोति, पश्चात् प्रशंसां करिष्यन्ति। एवं यज्ञकर्ता वस्तुतः राजसः अस्ति। इदानीं तामसयज्ञस्य स्वरूपं वर्णयति। विधिहीनमसृष्टान्नम् मन्त्रहीनमदक्षिणम् श्रद्धाविरहितं यज्ञं तामसं परिचक्षते। यो यज्ञः शास्त्रविधिरहितोऽस्ति, यद् अन्नम् अर्थात् परमात्मनः सृष्टिविधाने असमर्थमस्ति, मनसः अन्तराले निरोधनक्षमतारहितोऽस्ति, दक्षिणा अर्थात् सर्वस्वसमर्पणरहितोऽस्ति, तथा श्रद्धाविहीनोऽस्ति, एतादृशः यज्ञः तामसयज्ञः समुच्यते। एवं तामसः पुरुषः वास्तविकयज्ञं जानात्येव नहि, साम्प्रतं तपः प्रस्तूयते। देवद्विजगुरुप्राज्ञ पूजनं शौचमार्जवम् ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते। परमदेव परमात्मा द्वैतोपरि जयप्राप्तकर्तुः द्विजस्य सद्गुरोः ज्ञानीजनस्य च पूजनं पवित्रता, सरलता, ब्रह्मचर्यं तथा अहिंसा
शारीरं तपः समुच्यते। शरीरं सदा वासनाभिमुखं परिभ्रमति। इदं शरीरम् अन्तःकरणस्य उपर्युक्तवृत्त्यनुरूपं तापनं शारीरिकं तपः कथ्यते। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते। उद्वेगस्य अनुत्पादकं मधुरं हितावहं सत्यभाषणं च तथा परमात्मनि प्रवेशप्रदानसमर्थशास्त्रचिन्तनस्याभ्यासः नामजपश्चेदं वाचसं तपः समुच्यते। वाणी विषयोन्मुखान् विचारान् अपि व्यनक्ति। इमां वाणीं विषयाभिव्यञ्जनात् समाकृष्य परमसत्यपरमात्मनः दिशि नियोजनं वाचनिकं तपः कथ्यते। साम्प्रतं मानसं तपः वर्ण्यते। मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपो मानसमुच्यते। सर्वथा मनः प्रमुदितं स्यात्, सौम्यभावस्य स्थितिः, मौनावलम्बनम् अर्थात् इष्टातिरिक्तम् अपरस्य विषयस्य स्मरणमपि न भवेत्, मनसः निरोधः, अन्तःकरणस्य सर्वथा निर्मलता, इदं मनस्सम्बद्धं तपः उच्यते। उपर्युक्तत्रयाणाम् अर्थात् शरीरवाणी मनसां तपः एकीकृत्य सात्विकतपः वर्णितम्। श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते। फलं नेच्छता निष्कामकर्मयुतेन पुरुषेण परमश्रद्धया कृतानि उपर्युक्तत्रीणि तपांसि संयोज्य सात्विकं तपः कथ्यते। साम्प्रतं राजसं तपः वर्ण्यते। सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवम्। यत् तपः सत्काराय सम्मानाय पूजार्थं केवलं पाखण्डवृत्त्या क्रियते तदनुचितं चञ्चलं फलयुतं तपः राजसमुक्तम्। मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसमुदाहृतम्। यत्तपः मूर्खतापूर्वकं हठेन मनः वाणीं शरीरं पीडितं कृत्वा कस्यापि अन्यस्य अनिष्टाय प्रतिशोधभावनया सम्पाद्यते तत्तपः तामसं बोध्यम्। अनेन प्रकारेण सात्विकतपसि शरीरं मनः वाणी च एतेषाम् इष्टानुरूपं वर्तनं भवति। राजसतपसि तपसः क्रिया सैवास्ति, किन्तु दम्भेच्छया मानेच्छया च जनाः तपन्ति।
प्रायः महात्मनः गृहपरिवारत्यागानन्तरम् अपि उक्तविकाराणां भवन्ति समाश्रयाः। तृतीयं तामसं तपश्च विधिविहीनं भवति। अपरेभ्यः पीडाप्रदानस्य दृष्टिकोणेन क्रियते। इदानीं दानविधानं प्रस्तुतम्। दातव्यमिति यद्दानं दीयतेऽनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतम्। दानं प्रशस्तं कर्तव्यमस्ति इति भावनया यः देशं कालं सत्पात्रं समयानुकूलं प्राप्ते प्रत्युपकारस्य भावनां त्यक्त्वा दीयते तद्दानं सात्विकं समुच्यते। यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसं स्मृतम्। यद्दानं क्लेशेन तथा प्रत्युपकारभावनया इदं दानं करिष्यामि तत्प्रतिफलरूपेण इदं प्राप्स्यामि एवं फलमुद्दिश्य दत्तं दानं राजसं कथितमस्ति। अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतम्। यद्दानं सत्कारं विनैव तिरस्कारपूर्वकं सक्रोधम् अयोग्याय अनधिकारिणे दीयते तद्दानं तामसम् उक्तम्। पूज्य महाराजाः कथयन्ति स्म, हो कुपात्राय दानप्रदानेन दाता विनश्यति। साधु अनेन प्रकारेण श्रीकृष्णस्य कथनमस्ति यत् दानं कर्तव्यमस्ति। देशकालपात्रेषु च प्राप्तेषु दानस्य विनिमये उपकारस्य कामनारहितभावनया उदारतया दत्तं दानं सात्विकम् अस्ति। काठिन्येन देयं प्रतिफलभावनया देयं दानं राजसमुच्यते। विना सत्कारं च अप्रसन्नतया विपरीतदेशकाले कुपात्राय दत्तं दानं तामसमस्ति। किन्तु दानं तु दानमेव, यत्तु देहगेहादीनां सर्वेषां ममत्वं विहाय एकमात्रम् इष्टोपरि एव अस्ति निर्भरम्। तदर्थं दानविधानं सर्वश्रेष्ठम् अस्ति। तच्च अस्ति सर्वस्वस्य समर्पणम्। सम्पूर्णाभिः वासनाभिः निवर्त्य मनसः समर्पणं यथा श्रीकृष्णः उक्तवान्, मय्येव मन आधत्स्व। अतः दानं नितान्तम् आवश्यकम्। साम्प्रतं प्रस्तुतमस्ति ॐ तत्सतोः स्वरूपम्। ॐ तत्सदिति निर्देशो ब्रह्मणः त्रिविधः स्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा। अर्जुन, ॐ तत्सच्च एवं भूतं त्रिप्रकारकं नाम ब्रह्मणः निर्देशः स्मृतः। ब्रह्म निर्देशं करोति, स्मृतिं दापयति, संकेतं करोति, ब्रह्मणः परिचायकं चास्ति। तेनैव पुरा नाम पूर्वस्मिन् काले अर्थात् आरम्भे
ब्राह्मणवेदयज्ञादयश्च विरचिताः। अर्थात ब्राह्मणः यज्ञः वेदश्च ओम इति ब्रह्मपरिचायक शब्दतः एवं जायन्ते। ओम इति योगजन्यम्। ओम इत्यस्य सन्ततचिन्तनम् उक्त ब्राह्मणादीनामुत्पत्तिः नान्यः कश्चिदुपायः। तस्मादोमित्युदाहृत्य यज्ञदानतपः क्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनाम्। अतएव ब्रह्मविवेचकानां पुरुषाणां शास्त्रविधिना नियताः यज्ञदानतपसाञ्च क्रियाः निरन्तरम् ओम इति नामोच्चारणानन्तरमेव क्रियन्ते, येन तस्य ब्रह्मणः स्मरणं भवेत्। सम्प्रति तत् इति शब्दस्य प्रयोगः निर्दिश्यते। तदित्यनभिसन्धाय फलं यज्ञतपः क्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः। तत् अर्थात स परमात्मा एव सर्वत्रास्ति। अनेन भावेन फलम् अनिच्छन् शास्त्रद्वारा निर्दिष्ट नाना प्रकाराणां यज्ञानां तपसां दानानां च क्रियाः परमकल्याणस्य इच्छुकैः पुरुषैः क्रियन्ते। तच्छब्दः परमात्मानं प्रति समर्पणसूचकः अस्ति। अर्थात् जपस्तु ओम इत्यस्य करणीयः। यज्ञदानतपसां क्रियाकलापः तदुपरि निर्भरो भूत्वा कर्तव्यम्। इदानीं सत् शब्दस्य प्रयोगो विविच्यते। सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सच्छब्दः पार्थयुज्यते। सच्च योगेश्वरेण उक्तमस्ति यत् किमस्ति सत्। गीतायाः प्रारम्भे एव अर्जुनः प्रश्नं कृतवान् आसीत् यत् कुलधर्मः एव शाश्वतः अस्ति, सत्यमस्ति। तदा श्रीकृष्णः कथितवान्, अर्जुन, इदम् अज्ञानं त्वयि कुतः समागतम्? सत् वस्तुनः कालत्रयेऽपि न भवति अभावः, तं निर्मूलयितुं न शक्यते। असद्वस्तुनस्तु त्रिकाले नास्तित्वं वर्तते, तत् नावरोद्धुं शक्यते। वस्तुतः तत् किमस्ति वस्तु यस्य कालत्रयेऽपि न भवति अभावः? तच्च किम् असद्वस्तु यस्य कालत्रये नास्ति अस्तित्वम्? उक्तवान् श्रीकृष्णः, अयम् आत्मा एव सत्यमस्ति। भूतादिकानां च समस्तं शरीरं नश्वरमस्ति। आत्मास्ति सनातनः अव्यक्तः शाश्वतामृतस्वरूपश्च इदमेव परमसत्यम्। अत्र कथयति कृष्णः, सत् इदं परमात्मनः नाम सद्भावे सत्यं प्रतिभावे साधुभावे च प्रयुज्यते। पार्थ, यदा नियतं कर्म सांगोपांगरूपेण सम्यक् प्रकारेण भवितुमर्हेत् तदा सत्शब्दस्य प्रयोगः क्रियते। सत् इत्यस्य नायमर्थः यत् इदं वस्तु मामकम्। यदा शरीरमेव नास्ति मदीयं तदा
शरीरद्वारेण उपभोक्तव्यानि वस्तूनि कथं मम? नेदं सत् शब्दस्य प्रयोगः एकस्मिन् दिशि क्रियते। सद्भावे परमसत्यम् आत्मैव। इदं सत्यं प्रति भावः भवेत्, तं साधयितुं साधुभावः स्यात्। तस्य च प्राप्तिकारकं कर्म प्रशस्तरूपेण सम्भवेत्। तत्रैव सत् शब्दस्य प्रयोगः। अत उपरि कथयति श्रीकृष्णः। यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते। कर्म चैव तदर्थीयम् सदित्येवाभिधीयते। यज्ञस्य तपसः दानस्य च विधाने या स्थितिः मिलति तदपि सत् इत्थं कथ्यते। तदर्थीयं नाम तस्य परमात्मनः प्राप्त्यर्थं कृतं कर्म एव सत् इत्थं कथ्यते। अर्थात् तस्य परमात्मनः प्रापकं कर्म एव सत्। यज्ञदानतपांसि तु अस्य कर्मणः पूरकानि सन्ति। अन्ते निर्णयं ददानः कथयति कृष्णः यद् एतेषां कृते श्रद्धा अनिवार्या। अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्य नो इह। पार्थ, श्रद्धाविहीनं कृतं हवनं, दत्तं दानं, तप्तं तपः, अपरञ्चापि कृतं कर्म तत्सर्वम् असज्जायते इत्थं समुच्यते। तत् नास्मिन् लोके न च परलोके लाभदायकम् अस्ति। अतः समर्पणेन सह श्रद्धा नितान्तम् अनिवार्या। निष्कर्षः। अध्यायस्य आरम्भे एव अपृच्छत् अर्जुनः यद् भगवन् ये शास्त्रविधिं त्यक्त्वा श्रद्धायुतो भूत्वा यजन्ते, अर्थात् जनाः सततं भूतान् भवानीं च पूजयन्ति, तर्हि तेषां श्रद्धा कीदृशी? सात्विकी, राजसी, तामसी वा? अत उपरि योगेश्वरः श्रीकृष्णः प्रोवाच। अर्जुन, अयं पुरुषः श्रद्धायाः पुत्तलमस्ति। क्वचिन्न क्वचित् तस्य श्रद्धा स्थास्यति एव। यथा श्रद्धा तथा पुरुषः, यादृशी वृत्तिः तथैव पुरुषः। तेषां सा श्रद्धा सात्विकराजसतामसभेदेन त्रिधा भवति। सात्विकश्रद्धावन्तः देवान्, राजसश्रद्धायुक्ताः यक्षान्, नाम ये यशः शौर्यान् प्रयच्छेयुः तान्, राक्षसान्, नाम ये सुरक्षां दातुं शक्नुयुः तान्, तामसश्रद्धायुताश्च भूतप्रेतान् पूजयन्ति। शास्त्रविधिरहितैः पूर्वोक्तैः अर्चनैः त्रिप्रकारकाः श्रद्धालवः शरीरे स्थितं भूतसमुदायम्, अर्थात् स्वसङ्कल्पद्वारेण हृदयदेशस्थितं माम् अन्तर्यामिनं निर्बलं कुर्वन्ति, न तु पूजयन्ति। तान् सर्वान् त्वं निश्चयरूपेण असुरं जानीहि, अर्थात् भूतप्रेतयक्षरक्षसां तथा देवानामर्चकाः असुराः सन्ति। देवप्रसङ्गं श्रीकृष्णः अत्र तृतीयवारं प्रस्तुतं कृतवान्। सप्तमाध्याये तेनोक्तं यत् अर्जुन,
कामनाभिः येषां ज्ञानम् अपहृतं ते मूढबुद्धयः अपरान् देवान् अर्चयन्ति। नवमाध्याये तेनोक्तं यत् श्रद्धायुक्ताः ये भक्ताः अन्यान् देवान् पूजयन्ति तेऽपि माम् एव अर्चन्ति, किन्तु तेषां तत् पूजनम् अविधिपूर्वकम् अर्थात् शास्त्रनिर्धारितविधिभिन्नम् अस्ति, अतः सः प्रणश्यति। अस्मिन् 17 श्रीकृष्णः तान् आसुरीस्वभावयुक्तान् इति सम्बोधितवान्। श्रीकृष्णस्य शब्देषु एकस्य परमात्मनः पूजाविधानम् अस्ति। तदनन्तरं योगेश्वरः श्रीकृष्णः प्रश्नचतुष्टयम् उत्थापितवान्। आहारस्य, यज्ञस्य, तपसः, दानस्य च विषयकम्। आहारस्त्रिप्रकारकाः भवन्ति। सात्विकपुरुषेभ्यस्तु आरोग्यप्रदानकारकाः स्वभावतः प्रियाः स्निग्धाः आहाराः रोचन्ते। राजसपुरुषेभ्यः तिक्ततीक्ष्णोष्णवर्णयुक्तरोगवर्धकाः आहाराः रोचन्ते। तामसपुरुषेभ्यः उच्छिष्टं, पर्यूषितम्, अपवित्रञ्च इति आहाराः प्रियाः लगन्ति। शास्त्रविधिना निर्दिष्टो यज्ञः अर्थात् या आराधनायाः अन्तःक्रियाः सन्ति, यः मनसः निरोधं करोति, फलाकाङ्क्षारहितः यज्ञः सात्विकः समुच्यते। दम्भप्रदर्शनाय तथा फलप्राप्तये क्रियमाणः यज्ञः राजसः कथ्यते। शास्त्रविधिरहितः श्रद्धासहितोऽपि दानादिविहीनः यज्ञः तामसः उच्यते। परमदेवे परमात्मनि प्रवेशं प्रदापयितुं सम्पूर्णयोग्यताः यस्मिन् वर्तते तस्य प्राज्ञस्य सद्गुरोः सेवार्चनया अन्तःकरणेन अहिंसा, ब्रह्मचर्यं, पवित्रतानुरूपञ्च शरीरस्य तापनं, शारीरं तपः कथ्यते। सत्यं, प्रियं, हितकारकञ्च भाषणं, वाचनिकं तपः समुच्यते। मनः कर्मणि प्रवृत्तकरणम्, इष्टातिरिक्तविषयाणां न चिन्तनं, मौनधारणं, मानसं तपः कथ्यते। मनः वाणीं शरीरञ्च समाहृत्य इष्टाभिमुखं तपः सात्विकं तपः कथ्यते। राजसतपसि तपः सकामं क्रियते, यदा तु तामसं तपः शास्त्रविधिरहितं स्वेच्छाचारः मन्यते। कर्तव्यं परिकल्प्य देशकालयोः पात्रस्यापि च विचारं कृत्वा सश्रद्धं प्रदत्तं दानं सात्विकमुच्यते। कस्यापि लाभस्य लोभार्थं क्लेशेन दत्तं दानं राजसं कथ्यते। संक्रुद्धो भूत्वा कुपात्राय दत्तं दानं तामसं दानं कथ्यते। ओम तत्सत् शब्दत्रयस्वरूपं वर्णयन् योगेश्वरः श्रीकृष्णः प्रोवाच यद् इमानि नामानि परमात्मनः स्मृतिं दापयन्ति। शास्त्रविधिना निर्धारितानां तपसः, दानस्य, यज्ञस्य च आरम्भे ओम इत्यस्य प्रयोगः क्रियते। तथा च इष्टप्राप्तेः अनन्तरमेव ओम इति शब्दः पिण्डं त्यजति। तत्शब्दस्य अस्ति अर्थः स परमात्मा तं प्रति समर्पितो भूत्वा तत्कर्म भवति। यदा धारावाहीरूपेण कर्म भवितुमारभेत तदा सत् शब्दस्य प्रयोगो भवति। भजनमेव सद् अस्ति। सद्भावे साधुभावे च सत् शब्दस्य प्रयोगो भवति।
परमात्मनः प्राप्तौ सहायकस्य कर्मणः यज्ञस्य दानस्य तपसश्च परिणामः अस्ति सत् इत्यस्य प्रयोगो भवति। परमात्मनि प्रवेशदायकं कर्म निश्चयपूर्वकं सत् अस्ति, किन्तु एभिः साकं श्रद्धा अपरिहार्या। श्रद्धारहितो भूत्वा कृतं कर्म, दत्तं दानं, तप्तं तपः न अस्मिन् जन्मनि लाभकरं न च अग्रिमे जन्मनि एव। श्रद्धा सदा समाश्रयणीया। सम्पूर्णाध्याये श्रद्धोपरि प्रकाशः प्रसारितः तथा अन्ते ॐ तत् सत् इति त्रिपदस्य विशदं व्याख्यानं प्रस्तुतम्। यद् व्याख्यानं गीताश्लोकेषु प्रथमवारं समायातम्। अतः ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ॐ तत्सत् श्रद्धात्रयविभागयोगो नाम 17 इति श्रीमत्परमहंसपरमानन्दस्य शिष्यस्वामी अडगडानन्दकृते श्रीमद्भगवद्गीतायाः यथार्थगीताभाष्ये ॐ तत्सत् श्रद्धात्रयविभागयोगो नाम 17 हरिः ॐ तत्सत्।